ओम श्री परमात्मने नमः। अध्यात्म रामायण अयोध्या कांड चतुर्थ सर्ग। भगवान राम का माता से विदा होना तथा सीता और लक्ष्मण के सहित वनगमन की तैयारी करना। श्री महादेव उवाच। तथा सुमित्रा दृष्ट्वैनं रामं राज्ञीं ससंभ्रमा कौसल्यां बोधयामास रामोऽयं समुपस्थितः। श्रुत्यैव रामनामैषा बहिर्दृष्टिप्रवाहिता रामं दृष्ट्वा विशालाक्षम् आलिङ्ग्याङ्केन वेशयत्। मूर्धन्यवग्राय पस्पर्शगात्रं नीलोत्पलच्छवि भुङ्क्ष्वपुत्रेति च प्राह मिष्टमन्नं क्षुधार्दिता। रामः प्राह मे मातर्भोजनावसरः कृता दण्डकागमने शीघ्रं मम कालोऽद्य निश्चिता। कैकेयी वरदानेन सत्यसन्धा पिता मम भरताय ददौ राज्यं ममाप्यरण्यमुत्तमम्। चतुर्दश समास्तत्र योषित्वा मुनिवेशदृक् आगमिष्ये पुनः शीघ्रं न चिन्तां कर्तुमर्हसि। तच्छ्रुत्वा सहसोद्विग्ना मूर्छिता पुनरुत्थिता आह रामं सुदुःखार्ताः दुःखसागरसम्प्लुताः। यदि रामवनं सत्यं यासि चेन्नय मामपि त्वद्विहीना क्षणार्धं वा जीवितं धारये कथं। यथा गौरबालकं वत्सं त्यक्त्वा तिष्ठेन कुत्रचित् तथैव त्वां न शक्नोमि त्यक्तुं प्राणात् प्रियं सुतं। भरताय प्रसन्नश्चेद्राज्यं राजा प्रयच्छतु किमर्थं वनवासाय त्वमाज्ञापयति प्रियं। कैकेय्या वरदो राजा सर्वस्य वा प्रयच्छतु त्वया किमपराधं हि कैकेय्या वा नृपस्य वा। पिता गुरुर्यथा रामं तवाहम् अधिका ततः पित्राज्ञप्तो वनं गन्तुं वारेयमहं सुतं। यदि गच्छसि मद्वाक्यम् उल्लङ्घ्य नृपवाक्यता तदा प्राणान् परित्यज्य गच्छामि यं सादनं। लक्ष्मणोऽपि तथा श्रुत्वा कौसल्या वचनं रुषा उवाच राघवं वीक्ष्य दहन्निव जगत्त्रयम्। उन्मत्तं भ्रातृमनसं कैकेयी वशवर्तिनं बद्ध्वा निहन्मि भरतं तद्बन्धूनमातुलानपि। अद्य पश्यन्तु मे शौर्यं लोकान् प्रदहतः पुरा रामं त्वमभिषेकाय कुरु यत्नमरिन्दम। धनुष्पाणिरहं तत्र निहन्यां विघ्नकारिणः इति ब्रुवन्तं सौमित्रमालिङ्ग्य रघुनन्दनः। सूरुवशी रघुशार्दूलममात्यन्त्यहिते रताः जानामि सर्वं ते सत्यं किन्तु तत्समयो नहि। यदिदं दृश्यते सर्वं राज्यं देहादिकं च यत् यदि सत्यं भवेत् तत्र आयासा सफलस्यते। भोगा मेघवितानस्थविद्युल्लेखेव चञ्चला आयुरप्यग्निसन्तप्तो लोहस्थ जलबिन्दुवत्। यथा व्यालगलस्थोऽपि बिभेकोदंसानपेक्षते तथा कालाहीनाग्रस्तो लोको भोगान् शाश्वतान्। करोति दुःखेन हि कर्मतन्त्रं शरीरभोगार्थमहर्निशं नरः। देहस्तु भिन्ना पुरुषात् समीक्ष्यते को वात्र भोगः पुरुषेण भुज्यते। पितृमातृसुतभ्रातृदारबन्धवादिसङ्गमः प्रपायामिव जन्तूनां नद्यां काष्ठौघवञ्चलः। छायेव लक्ष्मीश्चपला प्रतीता तारुण्यम्बूर्मिदवद्ध्रुवं च स्वप्नोपमं स्त्रीसुखमायुरल्पं तथापि जन्तोरभिमान एषः। संसृतिः स्वप्नसदृशी सदा रोगादिसङ्कुला गन्धर्वनगरप्रख्या मूढस्तामनुवर्तते। आयुष्यं क्षीयते यस्मादादित्यस्य गतागतैः दृष्टवानेषां जरामृत्युः कथच्चिन्नैव बुध्यते। स एव दिवसा स एव रात्रिरेत्येव मूढधीः भोगान् अनुपतत्येव कालवेगं न पश्यति। प्रतिक्षणं चरत्ते तदायुरामघटाम्बुवत् सपत्ना इव रोगौहाः शरीरं प्रहरत्यहो। जराव्याघ्रिव पुरतस्तर्जयन्तस्तव तिष्ठते मृत्युः सहैव यात्येष सस्मयं सम्प्रतीक्षते।
देहे अहं भावमापन्नो राजाहं लोकविश्रुतः इत्यस्मिन् अनुतेजन्तुं क्रमे विड्भस्मसंहिते त्वगस्थिमांसविस्मूत्र रेतो रक्तादिसंयुतः विकारी परिणामी च देहात्मा कथं वद यमास्थाय भवान् लोकं दग्धुमिच्छति लक्ष्मण देहाभिमानिनः सर्वे दोषा प्रादुर्भवन्ति देहो अहमिति या बुद्धिर्विद्या सा प्रकीर्तिता नाहं देहश्चिदात्मेति बुद्धिर्विद्येव वर्ण्यते अविद्या संसृतिर्हेतुर्विद्या तस्या निवर्तिका तस्माद्यत्ना सदा कार्यो विद्याभ्यासे मुमुच्चवी कामक्रोधादयस्तत्र शत्रवा शत्रुसूदन तत्रापि क्रोध एवालं मोक्षविघ्नाय सर्वदा एनाविष्टा पुमान् हन्ति भ्रातृसुहृत्सखीन् क्रोधमूलो मनस्तापः क्रोधा संसारबन्धनं धर्मक्षयकरा क्रोधस्तस्मात् क्रोधं परित्यज्य क्रोध एष महान् शत्रुस्तृष्णा वैतरणी नदी संतोषो नंदनवनं शान्तिरेव हि कामधुक् तस्मात् शान्तिं भजस्वाद्य शत्रुरेव भवेन्नते देहेन्द्रियमनः प्राणबुद्ध्यादिभ्यो विलक्षणा आत्मा शुद्धा स्वयं ज्योतिरविकारी निराकृति यावद्देहेन्द्रियप्राणैर्विर्नत्वं तन्नात्मनो विदु तावत् संसार दुःखौघैः पीड्यन्ते मृतसंयुताः तस्मात् त्वं सर्वदा भिन्नम् आत्मानं हृदि भावय बुद्ध्यादिभ्यो बहिः सर्वम् अनुवर्तस्व माखिदा भुञ्जन् प्रारब्धमखिलं सुखं वा दुःखमेव वा प्रवाहपतितं कार्यं कुर्वन्नपि न लिप्यसे वाये सर्वर्थकर्तृत्वं वावहन्नपि राघव अन्तासुदस्तु भावस्त्वं लिप्यसे न च कर्मभिः एतन्मयोदितं कृत्स्नं हृदि भावय सर्वदा संसारदुःखैरखिलैर्वाद्यसे न कदाचन त्वम् अपि अम्बे मयादिष्टं हृदि भावय नित्यदा समागमं प्रतीक्षस्व न दुःखैः पीड्यसे चिरं न सदैकत्र संवासः कर्ममार्गानुवर्तिनां यथा प्रवाहपतिप्लवानां सरितां तथा चतुर्दश समासंख्या क्षणार्धमेव जायते अनुमन्यस्य मामम्ब दुःखं संत्यज्य दूरतः एवं चेत् सुखसंवासो भविष्यति वने मम इति युक्त्वा दण्डवन्मातु पादयोरपतच्चिरम् उत्थाप्याङ्के समावेश्य आशीर्भिरभिनन्दयत् सर्वे देवाः सगन्धर्वाः ब्रह्मविष्णुशिवादया रक्षन्तु त्वां सदा यान्तं तिष्ठन्तं निद्रयायुतम् इति प्रस्थापयामास समालिङ्ग्य पुनः पुनः लक्ष्मणोऽपि तदा रामं नत्वा हर्षा अश्रुगद्गदः आह राम ममान्तास्था संशयोऽयं त्वया हृतः यास्यामि पृष्ठतो राम सेवां कर्तु तदा दिशा अनुग्रहेष्टु मां रामं नो चेत् प्राणः त्यजाम्यहं तथेति राघवोऽप्यालक्षणं याहि मा चिरं प्रतस्ते तां समाधातुं गता सीतापतिर्विभु आगतं पतिमालोक्य सीता सुस्मितभाषिणी स्वर्णपात्रस्थसलिलैः पादौ प्रक्षालिभक्तिता पप्रच्छ पतिमालोक्य देवकीं सेनया विना आगतो वसिगताः कुत्र श्वेतच्छत्रं च ते कुतः वादित्राणि न वाद्यन्ते किरीटादिविवर्जिता सामन्तराजसहितं सभ्रमान्नागतोऽसि किम् इति स्म सीतया पृष्टो रामः सस्मितमब्रवीत् राजा मे दण्डकारण्ये राज्यं दत्ते शुभेऽखिलम् अतस्तत्पालनार्थाय शीघ्रं यास्यामि भामिनि अद्यैव यास्यामि वनं त्वं तु शुश्रूषमीपगा शुश्रूषा कुरु मे भातुर्न मिथ्यावादिनो वयम् इति ब्रुवन्तं श्रीरामं सीताभीताब्रवीद्वचः किमर्थं वनराज्यं ते पित्रा दत्तं महात्मना तामाह रामं कैकेय्यै राजा प्रीतो वरं ददौ भरताय ददौ राज्यं वनवासं ममानगे चतुर्दश समास्तत्र वासो मे किल याचिता
तया देव्या ददौ राजा सत्यवादी दयापरा। अतः शीघ्रं गमिष्यामि मा विघ्नं कुरु भामिनी। श्रुत्वा तद्रामवचनं जानकी प्रीतिसंयुता। अहमग्रे गमिष्यामि वनं पश्चात् त्वमेष्यसि इत्याह मां विना गन्तुं तव राघवनोचितं। तामाह राघवः प्रीता स्वप्रियां प्रियवादिनीं। कथं वनं त्वां नेष्येऽहं बहुव्याघ्रमृगाकुलं। राक्षसा घोररूपाश्च सन्ति मानुषभोजिनः। सिंहव्याघ्रवराहाश्च सञ्चरन्ति समन्ततः। कट्वमम्लफलमूलानि भोजनार्थं सुमध्यमे। अपूपानि व्यञ्जनानि विद्यन्ते न कदाचन। काले काले फलं वापि विद्यते कुत्र सुन्दरी। मार्गो न दृश्यते क्वापि शर्कराकण्टकान्वितः। गुहागहिवरसंवादं झिल्लीदंशादिविर्युतम्। एवं बहुविधं दोषं वनं दण्डकसंज्ञितं। पादचारेण गन्तव्यं शीतवातात्पादिमत्। शीतवातादपादिमत्। राक्षसादीन् वने दृष्ट्वा जीवितं यास्यसि अचिरात्। तस्मात् भद्रे गृहे तिष्ठ शीघ्रं द्रक्ष्यसि मां पुनः। रामस्य वचनं श्रुत्वा सीता दुःखसमन्विता। प्रत्युवाच स्फुरद्वक्त्रा किञ्चित् कोपसमन्विता। कथं मामीक्षसे त्यक्तुं धर्मपत्नीं पतिव्रताम्। त्वदनन्यां दोषां मां धर्मज्ञोऽसि दयापरः। तत्समीपे स्थिता राम को वा मा दर्शयेद्वने। फलमूलादिकं यद्यत्तव भुक्तावशेषितं। तदेवामृततुल्यं एतेन तुष्टा रमाम्याम्। त्वया सा चरन्त्या मे कुशाकाशाश्च कण्टकाः। पुष्पास्तरणतुल्या मे भविष्यति न संशयः। अहं त्वां क्लेशये नैव भवेयं कार्यसाधिनी। बाल्ये मां वीक्ष्य कश्चिद्वै ज्योतिशास्त्रविशारदः। प्राहते विपिने वासा पत्न्या सह भविष्यति। सत्यवादी द्विजो भूयाद् गमिष्यामि त्वया सह। अन्य किञ्चित् प्रवक्ष्यामि श्रुता मां नय काननम्। रामायणानि बहुशा श्रुतानि बहुभिर्द्विजैः। सीतां विना वनं रामो गतः किं कुत्रचिद्वद। अतस्त्वया गमिष्यामि सर्वथा त्वत्सहायिनी। यदि गच्छसि मां त्यक्त्वा प्राणं त्यक्ष्यामि ते अग्रतः। इति तं निश्चयं ज्ञात्वा सीताया रघुनन्दना। अब्रवीद्देवी गच्छ तं वनं शीघ्रं मया सह। अरुन्धत्यै प्रयच्छासु हारानाभरणानि च। ब्राह्मणेभ्यो धनं सर्वं दत्त्वा गच्छामहे वनम्। इति युक्ता लक्ष्मणेनासु द्विजानायूय भक्तितः। ददौ गवां वृन्दशतं धनानि वस्त्राणि दिव्यानि विभूषणानि। कुटुम्बवद्भ्यः श्रुतशीलवद्भ्यो मुदा द्विजिभ्यो रघुवंशकेतुः। अरुन्धत्यै ददौ सीता मुखान्याभरणानि च। रामो मातुः सेवकेभ्यो ददौ धनमनेकधा। स्वकान्ताः पुरवासिभ्यः सेवकभ्यस्तथैव च। पौरजानपदेभ्यश्च ब्राह्मणेभ्यः सहस्रशः। लक्ष्मणोऽपि सुमित्रां तं कौसल्यायै समर्पयत्। धनुष्पाणि समागत्य रामस्याग्रे व्यवस्थितः। रामः सीता लक्ष्मणश्च जग्मुः सर्वे नृपालयम्। श्रीराम सह सीतया नृपपथे गच्छन् शनैः सानुजः। पौरान् जानपदान् कुतूहलदृशः सानन्दमुद्वीक्षयन्। श्यामः कामसहस्रसुन्दरवपुः कान्तया दिशो भासयन्। पादन्यासपवित्रिता अखिलजगत् प्रापालयं तत्पितुः। इति श्रीमद् अध्यात्मरामायणे उमामहेश्वरसंवादे अयोध्याकाण्डे चतुर्थ सर्गः। बोलिए वृंदावन बिहारी लाल जी की जय। सियावर रामचंद्र जी की जय। उमापति महादेव जी की जय। आदिदेव भगवान सूर्य की जय। दुर्गा मैया की जय। अपने अपने गुरु गोविंद देव माता पिता भगवान की जय। जय जय श्री सीताराम।